अथ श्रीसूतसंहितायाम् ज्ञानयोगखण्डे चतुर्थोऽध्यायः ईश्वर उवाच अथातः सम्प्रवक्ष्यामि गार्हस्थ्यम् सङ्ग्रहेण ते अधीत्यवेदान् विविधान् पूर्वोक्तेनैव वर्त्मना आचार्यानुज्ञया युक्तः स्नात्वा गारहस्त्यमाविशेत् अनुकूले कुले गोत्रप्रवरादि विवर्जिते सूत्रोक्तेनैव मार्गेण कुलजाम् स्त्रियम् सर्वलक्षणसम्पन्नाम् साध्वीमन्याम् विवर्जयेत् रिक्षसञ्ज्ञाम् नदीसंज्ञाम् वृक्षसञ्ज्ञाम् च वर्जयेत् तया धर्मम् चरेन्नित्यम् सहितः संयतेन्द्रियः ऋतुकालेऽङ्गना सेवाम् कुर्यात्प्राज्ञः समन्त्रगम् भैक्ष्यार्थम् पचेन्नैवात्मकारणात् आत्मार्थम् यः मोहान् नरकार्थम् स जीवति जीवनं जीवनम् येषाम् सन्तानार्थम् च मैथुनम् ते मुच्यन्ते हि संसारान् नान्ये नारकिणः सदा याजनाध्यापनाभ्याम् च विशुद्धेभ्यः प्रतिग्रहात् यात्रार्थमर्जयेदर्थम् यागार्थम् वा द्विजोत्तमः निर्जने निर्भये देशे विणमूत्रादि विसर्जयेत् प्रक्षालयेद्गुदम् शिश्नम् पादद्वन्द्वम् करद्वयम् मृज्जलाभ्यां यथाशक्ति गन्धलेप निवृत्तये मनःशुद्धि मनःशुद्धिस्तावच्छौचम् विधीयते पश्चादाचमनं कुर्याद् दन्तकाष्ठम् च भक्षयेत् द्विराचम्य पुनः स्नात्वा कृत्यशेषं समाचरेत् प्राणायामत्रयम् कुर्यात् सावित्रीं च जपेद् बुधः उपस्थानम् ततः कुर्यान्मध्याह्नेऽप्येवमाचरेत् ब्रह्मयज्ञं द्विजः कुर्याद् वेदपारायणे रतः अन्यानि यानि कर्माणि नित्यं तानि समाचरेत् अग्निकार्यम् द्विजः कुर्याद् बलिकर्मादिकं तथा नित्यश्राद्धम् तथा दानमशक्तानां च रक्षणम् दयाम् सर्वेषु भूतेषु कुर्याद्गार्हस्थ्यमाश्रितः यति संरक्षणम् कुर्यादन्नपानादिभिः सदा यतिश्च ब्रह्मचारी च पक्वान्नस्वामिनाबुभौ तयोरन्नमदत्वा तु भुक्त्वा चान्द्रायणम् चरेत् यतिहस्ते जलम् दद्याद्भैक्षम् दद्यात् पुनर्जलम् तद्भैक्षम् मे रुणातुल्यम् तज्जलं सागरोपमम् गृही नित्य मश्नीयादुत्तमम् हि तत् द्विवारं वा मन्वहम् कुक्कुटाण्डप्रमाणेन हृष्टो ना विषादवान् होमे जपे च भुक्तौ च गुरुवृद्धाद्युपासने तथैवाचमने यज्ञोपवीति स्यान्न चान्यथा वैणवीम् धारयेदि सोदकम् च उद्धूलनं उद्धूलनम् सकृत्कुर्यात् सर्वदैवोक्तवर्त्मना त्रैयम्बकेण मन्त्रेण सतारेण शिवेन च त्रिपुण्ड्रम् धारयेन्नित्यम् गृहस्थाश्रममाश्रितः तेनाधीतम् श्रुतं तेन तेन सर्वमनुष्ठितम् येन विप्रेण शिरसि त्रिपुण्ड्रम् भस्मनाधृतम् त्रिपुण्ड्रम् धारयेद्भक्त्या मनसापि न लङ्घयेत् श्रुत्याभिधीयते तत्यागी पतितो भवेत् रुद्राक्षम् धारयेन्नित्यम् रुद्राक्षाणामिति श्रुतिः लिङ्गे समर्चयेन्नित्यम् देवदेवम् महेश्वरम् अग्नेनाधाय विधिवत् कुर्याद्यज्ञानन्तरम् यज्ञैः सर्वाणि पापानि विनश्यन्ति न संशयः प्रक्षीणाशेषपापस्य शुद्धान्तःकरणस्य तु देवदेवपरिज्ञाने वाञ्छाजायेत सुव्रता स्वर्गकामो यदि स्वर्गम् याति यज्ञाद्विजोत्तमः पुत्रमुत्पादयेत् स्वस्याम् पितरीणामृण शान्तये सत्यम् ब्रूयात् प्रियं ब्रूयात् सर्वभूतेषु सर्वदा एवम् समाचरन् विप्रो विरक्तश्चेद् गृहाश्रमात् सर्वकर्माणि वेदान्ताभ्यासयत्नवान् वेदान्तश्रवणाभावे पतितोऽयम् भवेद्ध्रुवम् विरक्तोऽपि धन्सेवा वा सन्यसेद्गृही बहूदके वा शक्तश्चेऽन्यसेद्विप्रः कुटीचके अविरक्तो गृही चान्ते बाणप्रस्थम् समाश्रयेत् अथवा यावदायुष्यम् सम्यगाचरेत। सम्यगाचरेत् गृहस्थादाश्रमाः सर्वे समुत्पन्नाः सुरक्षिताः गृहस्थ एव स्यादविरक्तो द्विजः सदा इति श्रीसूतसंहितायाम् ज्ञानयोगखण्डे गृहस्थाश्रमविधिनिरूपणम् नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः श्वर अथातः अथा सम्प्रवक्ष्यामि बाणप्रस्थाश्रमम् मुने पुत्रे भार्याम् विनिक्षिप्य गृहीत्वा वा समाहितः शुक्लपक्षे शुभे बारे शुभनक्षत्रसंयुते सुमुहूर्ते वनं गच्छेद् गृहस्थश्चोत्तरायणे यमादिसहितः शुद्धस्तपः कुर्यात्समाहितः शाकमूलफलाशी स्यात्तेशम् पूजयेद्बुधः ग्रामादाहृत्य वाष्णीयाद्ग्रासान् षोडशबुद्धिमान् जटाश्च बिभ्रियान्नित्यम् न खलोमानि नोत्सृजेत् वेदाभ्यासं सदा कुर्याद् वाग्यतः सुसमाहितः अग्निहोत्रं च जुहुयात् पञ्च यज्ञान् समाचरेत् क्षीरवासा कुर्यात् स्नानम् त्रिश्रवणम् बुध सर्वभूतानुकम्पी स्यात् प्रतिग्रह विवर्जितः वर्जयेन्मधुमांसानि भौमानि वनजानि च एकवारं समश्नीयाद् रात्रौ ध्यानपरो भवेत् जितेन्द्रियो जितक्रोधो भवेदध्यात्मचिन्तकः भूमौ शयीत सावित्रीं च जपेद् बुधः क्रोधपैशून्यनिद्रादि दूरतः परिवर्जयेत् कृच्छ्रम् चान्द्रायणम् कुर्यान् मासि मासि वने स्थितः ग्रीष्मे पञ्चतपाश्च स्याद् वर्षा स्वभ्रावकाशगः आर्द्रवासास्तु हेमन्ते क्रमशो वर्धयस्तपः उपस्पृश्य त्रिश्रवणम् पितृदेवांश्च तर्पयेत् एकपादेन तिष्ठेत वायुभक्षोब्दमध्यमे पयः पिवेच्छुक्लपक्षे कृष्णपक्षे च गोमयम् जीर्णपर्णाशनो वा स्यात् कृच्छ्रैर्वा वर्तयेत्सदा योगाभ्यासपरो भूत्वा ध्यायेत्पशुपतिम् शिवम् सोत्तरीयः शुक्लयज्ञोपवीतवान् अथवाग्नीम्समारोप्य स्वात्मनि ध्यानतत्परः अनग्निरनिकेतः स्यान्मुनिर्मोक्ष परो भवेत् सदोपनिषदभ्यासपरो बा स्यात्समाहितः त्रिपुण्ड्रोद्धूलनम् कुर्याद् गृहस्थस्योक्तमन्त्रतः यदा वैराग्यमुत्पन्नम् तदैव प्रव्रजेद्मनी बहूदके वा हंसे मुमुक्षुः परहंसके सर्वम् सङ्ग्रहरूपेण सम्यगुक्तं बृहस्पते तस्मात् सर्वप्रयत्नेन श्रद्धया बिद्धि सुब्रतो इति श्रीसूतसंहितायां ज्ञानयोगखण्डे बाणप्रस्थाश्रमविधिनिरूपणम् नाम पञ्चमोऽध्यायः अथ षष्ठोऽध्यायः ईश्वर उवाच अथातः सम्प्रवक्ष्यामि सन्न्यासम् मुनिसत्तमा चतुर्विधास्तु विज्ञेया भिक्षवो वृत्तिभेदतः कुटीचको मुनिश्रेष्ठ तथैव च बहूदकः हंसः परमहंसश्च तेषाम् वृत्तिम् बदामि ते कुटीचकश्च सन्न्यस्य स्वे, स्वे नित्यशः भिक्षामादाय भुञ्जीत स्वबन्धूनां गृहेऽथवा शिखे यज्ञोपबीति स्यात् त्रिदण्डी शोकमण्डलुः तपवित्रश्च काषायी गायत्रीं च जपेत् सदा सर्वाङ्गोद्धूलनं कुर्यात् त्रिपुण्ड्रम् च त्रिसन्धिषु शिवलिङ्गार्चनम् कुर्याच्छ्रद्धयैव दिने दिने बहूदकश्च सन्न्यस्य बन्धुपुत्रादिवर्जितः सप्तागारं चरेद्भैक्ष्य मेकान्नम् परिवर्जयेत् गोपालरज्जुसम्बद्धम् त्रिदण्डम् शिक्यमद्भुतम् पात्रम् जलपवित्रं च कौपीनम् च कमण्डलुम् आच्छादनं तथा कन्थाम् पादुकाम् छत्रमद्भुतं पवित्रमजिनं सूचीम् पक्षिणीमक्षसूत्रकम् योगपट टम्बहिर्वस्त्रम् मृत्खनित्रीम् कृपाणिकाम् सर्वाङ्गोद्धूलनम् तद्वत् त्रिपुण्ड्रम् चैव धारयेत् शिखे यज्ञोपवीति च देवताराधनेरतः स्वाध्यायी सर्वदा वाचमुत्सृजेत् स्थानतत्परः सन्ध्याकालेषु सावित्रीम् जपन्कर्म समाचरेत् हंसः कमण्डलुं शिक्यम् भिक्षापात्रं तथैव च कन्थाम् कौपीनमाच्छाद्य मङ्गवस्त्रम् बहिः पटम् एकं तु वैणवं दण्डम् धारयेन्नित्यमादरात् त्रिपुण्ड्रोद्धूलनम् कुर्याच्छिवलिङ्गम् समर्चयेत् अष्टग्रासं सकृन्नित्य मश्नीयात् सशिखं भवेत् सन्ध्याकालेषु सावित्री जपमध्यात्मचिन्तनम् तीर्थसेवां तथा कृच्छ्रम् तथा चान्द्रायणादिकम् कुर्वन् ग्रामैकरात्रेण न्यायेनैव समाचरेत् परहंसस्त्रिदण्डम् च रज्जुं गोपालनिर्मितम् शिक्यं जलपवित्रं च पवित्रं च कमण्डलुम् मजिनं सूचीम् मृत्खनित्रीम् कृपाणिकाम् शिखाम् यज्ञोपवीतम् च नित्यकर्म परित्यजेत् कौपीनाच्छादनम् वस्त्रम् कन्थाम् शीतनिवारिकाम् योगपट्टम् बहिर्वस्त्रम् पादुकाम् छत्रमद्भुतम् अक्षमालाम् च गृह्णीयाद् वैणवम् दण्डमव्रणम् अग्निरित्यादिभिर्मन्त्रैः कुर्यादुद्धूलनम् मुदा ओमोमेति च त्रिः प्रोच्य परहंसस्त्रिपुण्ड्रकम् मृत्पात्रम् कांस्यपात्रम् दारु वा दारुपात्रम् च वैणवम् पाणिपात्रम् च गृह्णीया दाचम्यैव तथोदरम् बहूदकानाम् हंसानाम् पाणिपात्रम् तथोदरम् कांस्यपात्रम् न विध्युक्तम् मृत्पात्रमिति हि श्रुतिः माधूकरमथैकान्नम् परहंस समाचरेत् नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः अस्मादियोगानुगुण्येन भुञ्जीत परहंसकः अभिशस्तं समुत्सृज्य सार्ववर्णिकमाचरेत् उत्तरोत्तरलाभेतु पूर्वं पूर्वं परित्यजेत् गुरुशुश्रूषया नित्य मात्मज्ञानं समभ्यसेत् स्नानं शौचमभिध्यानं सत्यान्द्रितविवर्जनम् कामक्रोधपरित्यागम् हर्षरोष विवर्जनम् लोभमोहपरित्यागम् दम्भदर्पादिवर्जनम् चातुर्मास्यम् च चा सर्वेषाम् वदन्ति ब्रह्मवादिनः कुटीचकाश्च हंसाश्च तथैव च बहूदकाः सावित्रीमात्रसम्पन्ना भवेयुर् मोक्षकारणात् प्रणवाद्यास्त्रयो वेदाः प्रणवेपर्यवस्थिताः तस्मात् प्रणवमेवैकम् परहंसः सदा जपेत् सन्ध्याकालेषु शु। शुद्धात्मा प्रणवेन समाहितः षट्प्राणायामकं कुर्याज्जपे दष्टोत्तरं शतम् विविक्तदेशमाश्रित्य सुखासीनः समाहितः यथाशक्ति समाधिस्थो भवेत् भवेत्सन्न्यासिनाम्बरः क्रमाद्वाक्रमतो विद्वानुत्तमाम् वृत्तिमाश्रयेत् उत्तमाम् वृत्तिमापन्नो न नीचाम् वृत्तिमाश्रयेत् उत्तमाम् वृत्तिमाश्रित्य नीचां वृत्तिं समाश्रितः आरुढपतितो ज्ञेयः बहिष्कृतः प्रव्रजन्तं द्विजं दृष्ट्वा स्थानाच्चलति भास्करः एष मे भित्वा भित्त्वा ब्रह्मलोकम् गमिष्यति रूपं तु द्विविधं प्रोक्तं चरं चाचरमेव चरं सन्न्यासिनाम् रूपमचरं मृण्मयादिकम् यस्याश्रमे यतिर्नित्यम् वर्तते मुनिसत्तमा न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते दुर्वृत्तो वा सुवृत्तो वा मूर्खो वा पण्डितोऽपि वा वेषमात्रेण सन्न्यासी पूज्यः सर्वेश्वरो यथा ब्रह्मचर्याश्रमस्थानां ब्रह्मादेवः प्रकीर्तितः गृहस्थानां च सर्वे स्युर्यतीनां तु महेश्वरः बाणप्रस्थाश्रमस्थानामादित्यो देवतामता तस्मात् सर्वेषु कालेषु पूज्यः सन्न्यासिनां हरः मृतेना दहनम् परहं परहंसस्य सर्वदा कर्तव्यं खननं तस्य नाशौचं नोदकक्रिया अश्वत्थस्थापनं कार्यम् तद्देशे ध्वर्युणा मुने अश्वत्थे स्थापिते तेन स्थापितो हि महेश्वरः दर्शनात् स्पर्शनात् तस्य सर्वं नश्यति पातकम् अन्येषामपि भिक्षूणाम् खननम् पूर्वमाचरेत् पश्चाद्गृही यथा शास्त्रम् कुर्याद्दहनमुत्तमम् अश्वमेधफलं तस्य स्नानमात्राद्विशुद्धता सर्वमुक्तं समासेन तव शिष्यस्य धीमतः तस्मादेतद्विजानीहि वेदान्तार्थप्रकाशनम् इति श्रीसूतसंहितायां ज्ञानयोगखण्डे संन्यासविधिनिरूपणं नाम षष्ठोऽध्यायः